अथ ऋणमोचक मंगल स्तोत्रम्। ओम मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ताच्च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणी गर्भसम्भूतं विद्युत्कान्ति समप्रभं कुमारं शक्तिहस्तं च मंगलं प्रणमाम्यहम्। स्तोत्रम् अंगारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीड़ा स्वल्पापी भवति क्वचित्। अंगारको महाभाग भगवन् भक्तवत्सला त्वां नमामि ममाशेष नृणमासो विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये यवमृत्यवः भयक्लेशमनस्ताप नश्यन्तु मम सर्वदा। अतिवक्त्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यम् रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्र विष्णूनाम् मनुष्याणाम् तु का कथा। तेन त्वम् सर्वसत्त्वेन गृहराजो महाबलः पुत्रां देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्य दुःखेन शत्रूणां भयात् ततः। एभिर्द्वादशभिः श्लोकैर्यस्तौति च धरासुतम् महतिं श्रियमाप्नोति या परो धनदो युवा। ओम मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ताच्च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणी गर्भसम्भूतं विद्युत्कान्ति समप्रभं कुमारं शक्तिहस्तं च मंगलं प्रणमाम्यहम्। स्तोत्रम् अंगारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीड़ा स्वल्पापी भवति क्वचित्। अंगारको महाभाग भगवन् भक्तवत्सला त्वां नमामि ममाशेष नृणमासो विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये यवमृत्यवः भयक्लेशमनस्ताप नश्यन्तु मम सर्वदा। अतिवक्त्र दुराराध्य
भोगमुक्तोजितात्मनः तुष्टो ददासि साम्राज्यम् रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्र विष्णूनाम् मनुष्याणाम् तु का कथा तेन त्वम् सर्वसत्त्वेन गृहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋण दारिद्र्य दुःखेन शत्रूणां भयात् ततः एभिर्द्वादशभिः श्लोकैर् यस्तौति च धरासुतम् महतिं श्रियमाप्नोति ह्या परो धनदो युवा। ओम मंगलो भूमिपुत्रश्च ऋणहरता धनप्रदः स्थिरासनो महाकायः सर्वकर्म विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणी गर्भसम्भूतं विद्युत्कान्ति समप्रभम् कुमारं शक्तिहस्तं च मंगलं प्रणमाम्यहम् स्तोत्रम् अंगारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारको महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष नृणमासो विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये यवमृत्यवः भयक्लेशमनस्ताप नश्यन्तु मम सर्वदा। अतिवक्त्र दुराराध्य भोगमुक्तोजितात्मनः तुष्टो ददासि साम्राज्यम् रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्र विष्णूनाम् मनुष्याणाम् तु का कथा तेन त्वम् सर्वसत्त्वेन गृहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्य दुःखेन शत्रूणां भयात् ततः एभिर्द्वादशभिः श्लोकैर् यस्तौति च धरासुतम् महतिं श्रियमाप्नोति ह्या परो धनदो युवा। ॐ मंगलो भूमिपुत्रश्च ऋणहरता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणी गर्भसम्भूतं विद्युत्कान्ति समप्रभम् कुमारं शक्तिहस्तं च
मंगलं प्रणमाम्यहम्। स्तोत्रम् अंगारकस्येतत् पठनीयं सदा नृभिः, न तेषां भौमजा पीड़ा स्वल्पापी भवति क्वचित्। अंगारको महाभागो भगवन् भक्तवत्सला, त्वां नमामि ममाश्चेष नृणमासो विनाशय। ऋणरोगादिदारिद्र्यम् ये चान्ये यवमृत्यवः, भयक्लेशमनस्ताप नश्यन्तु मम सर्वदा। अतिवक्त्र दुराराध्य भोगमुक्त जितात्मनः, तुष्टो ददासि साम्राज्यम् रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्र विष्णूनाम् मनुष्याणाम् तु का कथा, तेन त्वम् सर्वसत्त्वेन गृहराजो महाबलः। पुत्रान् देहि धनं देहि, त्वामस्मि शरणं गतः। ऋणदारिद्र्य दुःखेन शत्रूणां भयात् ततः। एभिर्द्वादशभिः श्लोकैर्यस्तौति च धरासुतम्, महतिं श्रियमाप्नोति या परो धनदो युवा। ओम मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः, स्थिरासनो महाकायः सर्वकर्म विरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः, धरात्मजः कुजौ भौमो भूतिदो भूमिनन्दनः। अंगारको यमश्चैव सर्वरोगापहारकः, वृष्टिकर्तापहर्ताच्च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत्, ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणी गर्भ सम्भूतं विद्युत्कान्ति समप्रभं, कुमारं शक्तिहस्तं च मंगलं प्रणमाम्यहम्। स्तोत्रम् अंगारकस्येतत् पठनीयं सदा नृभिः, न तेषां भौमजा पीड़ा स्वल्पापी भवति क्वचित्। अंगारको महाभागो भगवन् भक्तवत्सला, त्वां नमामि ममाशेष नृणमासो विनाशय। ऋणरोगादिदारिद्र्यम् ये चान्ये यवमृत्यवः, भयक्लेशमनस्ताप नश्यन्तु मम सर्वदा। अतिवक्त्र दुराराध्य भोगमुक्त जितात्मनः, तुष्टो ददासि साम्राज्यम् रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्र विष्णूनाम् मनुष्याणाम् तु का कथा, तेन त्वम् सर्वसत्त्वेन गृहराजो महाबलः। पुत्रान् देहि धनं देहि, त्वामस्मि शरणं गतः। ऋणदारिद्र्य दुःखेन शत्रूणां भयात् ततः। एभिर्द्वादशभिः श्लोकैर्यस्तौति च धरासुतम्, महतिं श्रियमाप्नोति या परो धनदो युवा। ॐ मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः, स्थिरासनो महाकायः सर्वकर्म विरोधकः। लोहितो लोहिताक्षश्च
सामगानां कृपाकरः धरात्मजः कुजौ भौमौ भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणी गर्भसंभूतं विद्युत्कान्ति समप्रभं कुमारं शक्तिहस्तं च मंगलं प्रणमाम्यहम् स्तोत्रम् अंगारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारको महाभाग भगवन् भक्तवत्सला त्वां नमामि ममाशेष नृणमासो विनाशय ऋणरोगादिदारिद्र्यम् ये चान्ये यवमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यम् रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनाम् मनुष्याणां तुका कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः पुत्रां देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां भयात् ततः एभिर्द्वादशभिः श्लोकैर् यस्तौति च धरासुतम् महतिं श्रियमाप्नोति ह्या परो धनदो युवा ॐ मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजौ भौमौ भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणी गर्भसंभूतं विद्युत्कान्ति समप्रभं कुमारं शक्तिहस्तं च मंगलं प्रणमाम्यहम् स्तोत्रम् अंगारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारको महाभाग भगवन् भक्तवत्सला त्वां नमामि ममाशेष नृणमासो विनाशय ऋणरोगादिदारिद्र्यम् ये चान्ये यवमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यम् रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनाम् मनुष्याणां तुका कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः
पुत्रां देहि धनं देहि त्वामस्मि शरणं गतः ऋण दारिद्र्य दुःखेन शत्रूणां भयात् ततः। एभिर्द्वादशभिः श्लोकैर्यस्तौति च धरासुतम् महतीं श्रियमाप्नोति या परो धनदो युवा। ओम मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्म विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजौ भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ताच्च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणी गर्भसंभूतं विद्युत्कान्ति समप्रभं कुमारं शक्तिहस्तं च मंगलं प्रणमाम्यहम्। स्तोत्रम् अंगारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारको महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष नृणमासो विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये यवमृत्यवः भयक्लेशमनस्ताप नश्यन्तु मम सर्वदा। अतिवक्त्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्र विष्णूनां मनुष्याणां तुका कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः। पुत्रां देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्य दुःखेन शत्रूणां भयात् ततः। एभिर्द्वादशभिः श्लोकैर्यस्तौति च धरासुतम् महतीं श्रियमाप्नोति या परो धनदो युवा। ॐ मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्म विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजौ भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ताच्च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणी गर्भसंभूतं विद्युत्कान्ति समप्रभं कुमारं शक्तिहस्तं च मंगलं प्रणमाम्यहम्। स्तोत्रम् अंगारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारको महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष
नृणमासो विनाशया ऋण रोगादि दारिद्र्यम ये चान्ये यव मृत्यवः भय क्लेश मनस्ताप नश्यन्तु मम सर्वदा। अतिवक्त्र दुराराध्य भोग मुक्त जितात्मनः तुष्टो ददासि साम्राज्यम रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्र विष्णूनां मनुष्याणां तुका कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः। पुत्रां देहि धनं देहि त्वामस्मि शरणं गतः। ऋण दारिद्र्य दुःखेन शत्रूणां भयात् ततः। एभिर्द्वादश भी श्लोकैर् यस्तौति च धरासुतम् महतिं श्रियमाप्नोति ह्यापरो धनदो युवा। ॐ मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणी गर्भसम्भूतं विद्युत्कान्ति समप्रभं कुमारं शक्तिहस्तं च मंगलं प्रणमाम्यहम्। स्तोत्रम् अंगारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारको महाभागो भगवन् भक्तवत्सल त्वां नमामि ममाशेष नृणमासो विनाशय ऋणरोगादिदारिद्र्यम् ये चान्ये यव मृत्यवः भय क्लेश मनस्ताप नश्यन्तु मम सर्वदा। अतिवक्त्र दुराराध्य भोग मुक्त जितात्मनः तुष्टो ददासि साम्राज्यम रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्र विष्णूनां मनुष्याणां तुका कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः। पुत्रां देहि धनं देहि त्वामस्मि शरणं गतः। ऋण दारिद्र्य दुःखेन शत्रूणां भयात् ततः। एभिर्द्वादश भी श्लोकैर् यस्तौति च धरासुतम् महतिं श्रियमाप्नोति ह्यापरो धनदो युवा। ॐ मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि
नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणी गर्भसंभूतं विद्युत्कान्ति समप्रभं कुमारं शक्तिहस्तं च मंगलं प्रणमाम्यहम्। स्तोत्रम् अंगारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीड़ा स्वल्पापि भवति क्वचित्। अंगारको महाभागो भगवन् भक्तवत्सला त्वां नमामि ममाशेष नृणमासो विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये यवमृत्यवः भयक्लेशमनस्ताप नश्यन्तु मम सर्वदा। अतिवक्त्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्र विष्णूनां मनुष्याणां तुका कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः। पुत्रां देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्य दुःखेन शत्रूणां भयात् ततः। एभिर्द्वादशभिः श्लोकैर्यस्तौति च धरासुतम् महतिं श्रियमाप्नोति ह्यापरो धनदो युवा। ॐ मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः। धरात्मजः कुजौ भौमो भूतिदो भूमिनन्दनः। अंगारको यमश्चैव सर्वरोगापहारकः। वृष्टिकर्तापहर्ताच्च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणी गर्भसंभूतं विद्युत्कान्ति समप्रभं कुमारं शक्तिहस्तं च मंगलं प्रणमाम्यहम्। स्तोत्रम् अंगारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीड़ा स्वल्पापि भवति क्वचित्। अंगारको महाभागो भगवन् भक्तवत्सला त्वां नमामि ममाशेष नृणमासो विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये यवमृत्यवः भयक्लेशमनस्ताप नश्यन्तु मम सर्वदा। अतिवक्त्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्र विष्णूनां मनुष्याणां तुका कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः। पुत्रां देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्य दुःखेन शत्रूणां भयात् ततः। एभिर्द्वादशभिः श्लोकैर्यस्तौति च धरासुतम् महतिं श्रियमाप्नोति ह्यापरो धनदो युवा।
ॐ मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ताच्च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणी गर्भसम्भूतम् विद्युत्कान्ति समप्रभम् कुमारं शक्तिहस्तं च मंगलं प्रणमाम्यहम् स्तोत्रम् अंगारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारको महाभाग भगवन् भक्तवत्सला त्वां नमामि ममाशेष नृणमासो विनाशय ऋणरोगादिदारिद्र्यम् ये चान्ये यवमृत्यवः भयक्लेशमनस्ताप नश्यन्तु मम सर्वदा अतिवक्त्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यम् रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्र विष्णूनाम् मनुष्याणाम् तु का कथा तेन त्वम् सर्वसत्त्वेन गृहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्य दुःखेन शत्रूणां भयात् ततः एभिर्द्वादशभिः श्लोकैर्यस्तौति च धरासुतम् महतिं श्रियमाप्नोति ह्यापरो धनदो युवा।